आत्मीय मित्राणि, अद्य इदानीं संस्कृतभाषायां सम्भाषणं किमर्थं करणीयम् इति विषये किञ्चित् चिन्तनं कुर्मः। सहजतया जनाः प्रश्नं कुर्वन्ति, भवन्तः सर्वदा संस्कृते सम्भाषणं करणीयम् इति वदन्ति, संस्कृतसम्भाषणशिबिरं, तर्हि किमर्थं संस्कृते तथा सम्भाषणं करणीयम्? यथा विद्यालये वयं पठामः लिखामः संस्कृतेन पर्याप्तं खलु इति। अपि च इतरासु भाषासु वयं व्यवहारं कुर्मः, दैनन्दिनजीवनस्य व्यवहारं सम्पादयितुम् अन्याः भाषाः सन्ति, संस्कृतेन व्यवहारस्य का आवश्यकता? एवं बहुविधाः प्रश्नाः भवन्ति। तत्र प्रथमं तावत् संस्कृतं भाषा इति विषयः। भाषा इति शब्दस्य कः अर्थः? शब्दस्य मूलधातुः अस्ति भाषृ व्यक्तायां वाची इति। वाक् शब्दस्य सप्तमी एकवचनं वाची। वाची इत्यस्य विशेषणं प्रयुक्तं व्यक्तायाम् इति। प्रकटरूपेण ध्वनिरूपेण विद्यमाना भाषा इति। भाषते इति भाषा। पठति इति पठु धातुतः लिख धातुतः भाषा शब्दः न व्युत्पन्नः। भाषृ धातुतः भाषते इति भाषा। अतः संस्कृतेन भाषणीयम्, तदा एव सा भाषा भवति। किञ्च अहं भारतदेशे सर्वत्र प्रवासं करोमि, सर्वत्र संस्कृतेन सम्भाषणं करोमि। 8 वर्षपूर्वम् एका घटना जाता। आन्ध्रप्रदेशे राजमण्ड्री इत्यत्र कश्चन संस्कृतभारतीद्वारा आयोजितः शिक्षकप्रशिक्षणशिबिरम् आसीत्। तत्र गतः अहं माम् एकां पत्रकारगोष्ठीं स्वीकर्तुम् उक्तवन्तः। पत्रकारगोष्ठ्यां 10-12 पत्रकाराः आगतवन्तः। आरम्भे एव अहं तान् उद्दिश्य उक्तवान्, अहम् आरम्भे तत्र इंग्लिश भाषायाम् उक्तवान्, ऐ विल् स्पीक् इन् संस्कृत फार् 2 minutes and afterwards I will talk in English इति। 5-6 पत्रकाराः उक्तवन्तः, वयं संस्कृतं न जानीमः, कृपया भवान् इंग्लिश भाषायां वदतु। अहं पुनः उक्तवान्, गिव् मी 2 minutes टाइम। एकः पत्रकारः कोपेन उक्तवान्, न शास्त्री, ऐ डोंट नो संस्कृत, वाट् एवर् यू वांट टू टेल इन इंग्लिश। अहं तद्विषये अधिकं किमपि न चिन्तितवान्। अहम् आरम्भं कृतवान्। अस्माकं देशः भारतदेशः, भारतस्य प्राचीनभाषा संस्कृतभाषा। संस्कृतभाषा केवलं प्राचीनभाषा न, आधुनिकभाषा अपि। संस्कृतभाषायां सम्भाषणम् अत्यन्तं सरलम्। अहं भारतदेशे सर्वत्र यात्रां करोमि, सर्वत्र संस्कृतेन वदामि। कन्याकुमारीतः काश्मीरपर्यन्तं प्रवाससमये अहं संस्कृतेन एव सम्भाषणं करोमि। रेल स्थानके, बस् स्थानके सामान्य कूली जनः अपि मम संस्कृतं श्रुत्वा अर्थं जानाति, कष्टं नास्ति। तत्र कारणं सर्वभारतीयभाषासु अधिकाः शब्दाः संस्कृतशब्दाः, अतः ते अर्थं जानन्ति। एतावदुक्त्वा अहं स्थगितवान्। यदा अहं मौनम् अभवं तदा सः पत्रकारः यः क्रुद्धः आसीत्, ऐ डोंट नो संस्कृत इति यः उक्तवान्, तस्य मुखात् एकं वाक्यम् आगतं, दिस् संस्कृत ऐ कैन अंडरस्टैंड। यदि दिस् इति विदिन् कोट, दिस् संस्कृत इफ यू कैन अंडरस्टैंड, then which is that Sanskrit which you don't understand? That Sanskrit yat bhavan kakshayam pathitavan, that Sanskrit yat bhavan mandireshu athava karmakandadishu pujadishu mantra rupena shrutavan, that Sanskrit yat bhavan shloka rupena stotra rupena shrutavan athava pathitavan, tat कष्टम इति भासते। तर्हि
दिस् संस्कृत इत्युक्ते तस्य अर्थः सम्भाषणसंस्कृतम्। दैनन्दिनजीवनस्य सामान्यव्यवहारस्य संस्कृतं सरलं भवति। तथा तु सर्वासु अपि भाषासु सरलभाषा प्रौढभाषा इति भवति। संस्कृते अपि तथैव। यथा इंग्लिश मध्ये सम्भाषण इंग्लिश सरलं, साहित्यस्य इंग्लिश प्रौढं भवति, संस्कृते अपि तथैव सम्भाषणसंस्कृतं सरलं भवति। तर्हि संस्कृतेन सम्भाषणेन कः लाभः? प्रथमलाभः, ये श्रोतारः भवन्ति ते अर्थम् अवगच्छन्ति। यदा अस्माभिः कथ्यमानं तेन अवगम्यते, ओ दिस् संस्कृत एतत् संस्कृतम् अवगच्छामि। अस्माकम् अनुभवः कार्यकर्तॄणां, यदा वयं तत्र तत्र समाजमध्ये गत्वा संस्कृतेन सम्भाषणं कुर्मः, तदा अन्यजनाः वदन्ति, ओ अहम् अवगच्छामि, एतावत् सरलमस्ति वा? एकत्र एक अस्माकं कार्यकर्ता आसीत्, पार्श्वे एक विद्वान् आसीत्। द्वौ अपि यदा अन्येन सह संस्कृतेन वदतः स्म, तदा सः अन्यः उक्तवान्, पश्यतु एतस्य कार्यकर्तुः संस्कृतम् अहम् अवगच्छामि, तस्य संस्कृतप्राध्यापकस्य संस्कृतम् अहं न अवगच्छामि। किमर्थं? प्राध्यापकः यदा वदति स्म तदा किञ्चित् सः साहित्यभाषया प्रौढभाषया वदति स्म, एतस्य अवगमनं न भवति। भवतु नाम सः एकः विषयः। परन्तु संस्कृतेन यदि वयं सरलसंस्कृतेन सम्भाषणं कुर्मः, जनानां विचारपरिवर्तनं भवति। संस्कृतं सरलम् इति। अद्य संस्कृतविषये ये आक्षेपाः सन्ति, तत्र एकः आक्षेपः एषः, यत् संस्कृतं कठिनं। तर्हि तस्य परिवर्तनं भवति, जनानां विचारपरिवर्तनं भवति। किञ्च द्वितीयाक्षेपः कः? संस्कृतं निर्जीवम् इति, न जीवति। किमर्थम् एषा भावना आगता? संस्कृतभाषा निर्जीवभाषा इति भावना किमर्थम् आगता? एकं कारणमस्ति, ब्रिटिश् जनाः अत्र भारते शासनं कर्तुम् इच्छन्ति स्म। तदर्थम् अत्रत्य संस्कृतिः नाशनीया, तर्ह्येव तेषामत्र जनमानसं यदि विकृतं करोति तर्हि अत्र शासनं कर्तुं सरलं भवति। तदर्थम् अत्रत्य सांस्कृतिकभाषा, संस्कृत्याः नाशः करणीयः चेत् सांस्कृतिकभाषायाः नाशः करणीयः। सांस्कृतिकभाषा संस्कृतभाषा, तस्याः नाशनं कर्तुं ते भिन्नभिन्न उपायान् कृतवन्तः। तत्र एकः उपायः एषः, यत् संस्कृतं निर्जीवभाषा इति निरन्तरं प्रचारः। गत 150 वर्षाणि यावत् निरन्तरम् एवमेव निर्जीवभाषा इति उक्तम् इति कारणतः अपि जनाः सर्वे तथैव चिन्तयन्ति, संस्कृतं न जीवति, निर्जीवभाषा। केवलं तन्न, जनाः न शृण्वन्त्यपि। लोकैः जनैः व्यवह्रियमाणा सा संस्कृतभाषा यदा जनानां श्रुतिपथम् आगच्छति, रेल स्थानके, बस् स्थानके, गृहे, कार्यालये, यन्त्रागारे, तत्र तत्र विपण्यां, तत्र तत्र जनैः स्वच्छन्दतया सहजतया व्यवह्रियमाणा भाषा यदा जनैः श्रुता भवति, तदा ते अपि संस्कृतं जीवति इति जनाः अपि चिन्तयन्ति। तदर्थम् अस्माभिः नित्यजीवने दैनन्दिनजीवनस्य भिन्नभिन्नक्षेत्रेषु, प्रसङ्गेषु, सन्निवेशेषु अस्माभिः संस्कृतेन व्यवहारः करणीयः, संस्कृतेन भाषणं करणीयम्। तदा जनानां विचारपरिवर्तनं भवति, संस्कृतभाषा जीवति इति। तृतीयः आक्षेपः संस्कृतविषये, यत् संस्कृतम् एकवर्गविशेषस्य भाषा। यद्यपि तत्र तस्मिन् आक्षेपे सत्यं नास्ति। कदापि एकजातिविशेषस्य भाषा संस्कृतभाषा न आसीत्। वेदानां सम्पादक व्यासस्य एव स्वीकरोतु, सः एक सूतमहिलापुत्रः। आदिकवि वाल्मीकिं स्वीकरोतु, सः एक व्याधः आसीत्। कविकुलगुरुः कालिदासः एकः अजपालकः आसीत्, जातः आसीत्। भोजः, श्रीहर्षः इत्यादि क्षत्रिय महान्तः संस्कृतपण्डिताः। मृच्छकटिकस्य कर्ता शूद्रकः। सर्वजातीयाः संस्कृतज्ञाः आसन्।
प्राचीनकाले केवलं न, पुरातनकथां वदति इति मा वदति। अद्य भारतदेशे यावन्तः संस्कृतज्ञाः सन्ति तेषां यदि जातिशः सूचीं स्वीकरोति तर्हि प्रतिशतं स्वीकरोतु। हिन्दुसमाजस्य केवलम् इत्यपि अहं न वदामि, भारतस्य या जनसङ्ख्या अस्ति तत्र भिन्नभिन्नजातयः सन्ति। ब्राह्मण क्षत्रिय वैश्य मुस्लिम क्రైస్తవ जैन बौद्धादयः ये यावन्तः सन्ति सिक्खादि बान्धवाः, हिंदू समाज समग्र भारतदेशस्य प्रतिशतं यावदस्ति तदेव तत्समान प्रतिशतरूपेण संस्कृतशिक्षकाः अपि सन्ति। भारतदेशे यावत् संस्कृतपाठशालाः सन्ति, पाठशाला स्वामिनः अपि समाजस्य भिन्न भिन्न जाति प्रमुखाः सन्ति। अतः संस्कृतभाषा कस्यचित् एकजातिविशेषस्य भाषा न, परन्तु एतस्य अनुभूतिः जनैः भवेत् खलु, जनानां सा अनुभूतिः भवेत्। तद् कदा भवति? यदा वयम् एवं वार्तालापं कुर्मः, केनचित् सह अपि वार्तालापं कुर्मः, जातिं न पश्यामः, सर्वैः सह वार्तालापं कुर्मः, अपि च सा सम्भाषणभाषा जनानां मध्ये संक्रांता भवति जातिमतादि भेदं विना। एवं संस्कृतभाषा सर्वेषां भाषा इति भावना अपि यदा सर्वैः संस्कृतेन सम्भाषणं क्रियते तदा भवति। तदर्थमपि एवं भाषाविषये यदा आक्षेपत्रयमस्ति, कठिनं निर्जीवं जातिविशेषीयम् इति, तत्सर्वमपि अपसारितं भवति संस्कृतसम्भाषणेन। तदर्थमपि अस्माभिः संस्कृतेन सम्भाषणं करणीयं। किञ्च भाषा अभ्यासः कथं भवति? वयं मातृभाषां कथं गृहीतवन्तः? श्रुत्वा श्रुत्वा उक्त्वा उक्त्वा मातृभाषाभ्यासं कुर्मः। तथैव संस्कृतस्यापि अभ्यासः करणीयः। वयं मातृभाषां लिपिमाध्यमेन न पठितवन्तः, पुस्तकमाध्यमेन न पठितवन्तः, शिक्षकः न पाठितवान्, परन्तु गृहे सहजतया माता पिता भ्राता भगिनी सर्वे तां भाषां वदन्ति, श्रुत्वा शृण्वन्तः शृण्वन्तः वदन्तः वदन्तः अभ्यासं कुर्मः। संस्कृतस्य अपि तथैव मातृभाषायाः अभ्यासः यथा तथा वयं कुर्मः, अभ्यासं कुर्मः। तदर्थमपि अस्माभिः संस्कृतेन सम्भाषणं करणीयं, गृहे अपि करणीयम्, अन्यत्रापि करणीयम्। मातृभाषा न, द्वितीयभाषायाः अभ्यासः, प्रथमभाषायाः अभ्यासः कथं भवति? परिसरे या भाषा भवति तां भाषां बालः शृणोति, शृण्वन् शृण्वन् श्रावं श्रावं सः द्वितीयभाषायाः अभ्यासं करोति, मातृभाषायाः अनन्तरम् अन्यभाषायाः अभ्यासं करोति। तर्हि तदर्थमपि अस्माभिः यदि सर्वत्र संस्कृते सम्भाषणं क्रियते तत् सम्भाषणं शृण्वन्तः जनाः अभ्यासं कुर्वन्ति। वयं पश्यामः, अस्माकम् अनुभवः, वयं कार्यालये अत्र तत्र यदा एवं संस्कृतेनैव वदन्तः भवामः तदा तत् श्रुत्वा श्रुत्वा अन्ये अपि कतिचन वाक्यानि गृह्णन्ति। भाषायाः व्यवस्थिताध्ययनं भिन्नं, सहजतया ग्रहणं भिन्नं। श्रूयमाणभाषां सहजतया गृह्णन्ति। तदर्थमपि अस्माभिः संस्कृतेन सम्भाषणं करणीयं। किञ्च सर्वस्य अपि मानवस्य भाषाध्ययनस्य, भाषाग्रहणस्य, अधिगमनस्य भगवद्दत्तं कौशलमस्ति। अत्र स्वयं बुद्धिः कार्यं करोति। कथं? यदा शृणोति, शब्दान् शृणोति, बुद्धिः तद्विषये विश्लेषणं करोति। किञ्चित् वस्तु पश्यति, किञ्चित् ध्वनिं शृणोति। मात्र शिशुः अपि तथैव अभ्यासं करोति, अन्ये अपि प्रथमभाषायाः अपि वयं किञ्चित् वस्तु पश्यामः, तत्सम्बद्ध नाम शृणुमः, अस्य शब्दस्य अयम् अर्थविशेषः इति बुद्धिः अवगच्छति। तथैव प्रसङ्गविशेषे कश्चन शब्दः कथ्यते, कश्चन लब्धः कथमस्ति इति पृच्छति, तस्मिन् प्रसङ्गविशेषे कथमस्ति इति शब्दस्य अर्थं वयम् अवगच्छामः।
यथा मातृभाषायामपि तथैव पृच्छामः कुशलं वा इति। एवम् अत्र तु संस्कृतविषये तु काठिन्यं नास्ति एव। सर्वभारतीयभाषासु 60%, 70% शब्दाः संस्कृतशब्दाः, वाक्यरचना अपि समाना, ध्वनिव्यवस्था अपि समाना, अतः अवगमने क्लेशः न भवति। अवगमनसमये तत्र श्रवणसमये अवगच्छन्तः ते भाषां गृह्णन्ति। अतः जनानां संस्कृतशिक्षणाय, सहजतया संस्कृतशिक्षणाय अपि अस्माभिः संस्कृतेन सम्भाषणं करणीयम्। किञ्च तत्र पाठनसमये अपि कथं, यदि भाषाभ्यासस्य 4 सोपानानि श्रवणं, भाषणं, पठनं, लेखनम् इति, तत्र भाषणम् इति एतद् बहु प्रधानं। केचन इदानीं संस्कृते पठितुं शक्नुवन्ति, पठित्वा अवगन्तुं शक्नुवन्ति, परन्तु पठित्वा अवगन्तुं समर्थः इति कारणेन सः संस्कृते भाषितुं शक्नोति इति ग्यारण्टी नास्ति। कश्चन संस्कृतं श्रुत्वा अवगच्छति, परन्तु श्रुत्वा अवगच्छति इति कारणतः वक्तुं शक्नोति इति नास्ति। कश्चन संस्कृतेन लेखितुमपि शक्नोति, लेखनसामर्थ्ये सत्यपि तस्य भाषणसामर्थ्यं भवत्येव इति नास्ति। अतः श्रवणसामर्थ्ये सति, पठनसामर्थ्ये सति, लेखनसामर्थ्ये सत्यपि भाषणसामर्थ्यं भवति इति वक्तुं न शक्यते। परन्तु यस्य भाषणसामर्थ्यमस्ति तस्य श्रवणसामर्थ्यमपि भवति, पठनसामर्थ्यमपि भवति, लेखनसामर्थ्यमपि भवति। तर्हि अन्येषां त्रयाणां कौशलानां शिक्षणार्थमपि भाषणकौशलं बहु महत्वभूतं। यतः भाषणसामर्थ्ये सति अन्य कौशलानि तु भवत्येव। तस्मात् छात्राय भाषणकौशलं दातव्यं। भाषणकौशलं दातव्यं चेत् भाषणमेव करणीयं, तद्विना न भवति। भाषणाभ्यासः कथं? वस्तुतः भाषाभ्यासः कथम् इत्यपि अस्माभिः यदि चिन्त्यते, भाषा नाम किञ्चन कौशलं। कौशलस्य अभ्यासः कथं करणीयः? पुनः पुनः प्रयोगेण एव भवति, अन्यथा न। कौशल अभ्यासः अभ्यासेन भवति, प्रयोगेण भवति, अन्यथा न, दर्शनेन न भवति। उदाहरणं वदामि। टङ्कणमस्ति, टङ्कणस्य अभ्यासः करणीयः चेत् अङ्गुल्या चालनं करणीयं। सैकल् चालनं किञ्चन कौशलं, तस्य अभ्यासः करणीयः चेत् सैकल् उपरि उपविश्य अभ्यासः करणीयः, चालनाभ्यासः करणीयः। आसन्दे उपविश्य पादचालनेन सैकल् चालनं न शक्यम्। अथवा कार् चालनं करणीयं। कार् चालनं करणीयं चेत् कार्यानं स्वीकृत्य मार्गे चालनीयं। शोरूम मध्ये उपविश्य, गाराज् मध्ये उपविश्य कार् चालनं कर्तुं न शक्यते, मार्गे अभ्यासः करणीयः। अथवा तरणाभ्यासः करणीयः इति चिन्तयन्तु। तरणं नाम किञ्चित् कौशलं। तर्हि तरणाभ्यासः करणीयः चेत् भवान् शय्यायां हस्तचालन पादचालन अभ्यासेन तरणं कर्तुं न शक्नोति। तरणतडागं गच्छति, तत्र तरणतडागे बहुजनाः तरणं कुर्वन्तः भवन्ति। भवान् 1 घण्टापर्यन्तं पश्यति कथं तरणं कुर्वन्ति इति। अनन्तरम् उत्साहेन यदि जले अवतरति भवान् तरणं कर्तुं शक्नुयात् वा? नैव, भवान् अन्तः गच्छेत् तावदेव, तरणं कर्तुं न शक्नुयात्। अथवा किञ्चन तरणशास्त्रमिति पुस्तकमस्ति इति चिन्त्यताम्। तत् पुस्तकम् आरम्भतः आन्तं पठित्वा भवान् यदि निमज्जनं करोति, पुनः उपरि न गच्छेत्, तावदेव, जलं पिबेत्। अथवा कश्चन तरणं कथं करणीयम् इति उपन्यासं करोति, भाषणं करोति, घण्टां यावत् तद् भाषणं पूर्णं श्रुत्वा भवान् प्राप्तप्रेरणः गत्वा जले कूर्दनं करोति, परलोकं गच्छति, तावत् तरणं कर्तुं न शक्नोति। तर्हि तरणाभ्यासः कथं करणीयः? यथा तरणाभ्यासः जले तथा भाषाभ्यासः मुखे। उक्त्वा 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 एव अभ्यासः करणीयः। श्रुत्वा उक्त्वा श्रुत्वा उक्त्वा भाषाभ्यासः करणीयः। तरणं नाम किञ्चन कौशलं, भाषा अपि तथैव किञ्चन कौशलं। तस्य कौशलस्य अभ्यासः मुखेन उक्त्वा एव करणीयः। तदर्थमपि
अस्माकं भाषाभ्यासाय अस्माभिः संस्कृतेन भाषणं करणीयम्, इतरेषां भाषाभ्यासाय अपि अस्माभिः संस्कृतेन सम्भाषणं करणीयं। तदर्थमपि संस्कृतेन भाषणं करणीयं, सम्भाषणं करणीयम्। कदाचित् अस्माकं सङ्कोचः भवति, संस्कृतस्य भाषारचनाज्ञानम् अस्माकमस्ति, नियमज्ञानमस्ति, परन्तु वक्तुं न शक्नोति। सङ्कोचकारणेन अपि सङ्कोचनिवारणं करणीयं, तदर्थमपि वक्तव्यमेव। यावत्पर्यन्तं न वदति तावत्पर्यन्तं सङ्कोचः न अपगच्छति। यथा शीतलकाले शीतलजलेन स्नानं करणीयं चेत् यावत्पर्यन्तं जलं शरीरोपरि न स्थापयति तावत्पर्यन्तं सङ्कोचः अपगतः न भवति। एकवारं शरीरे जलं पतितं तदनन्तरं शैत्यभयं न भवति, तावत्पर्यन्तं शैत्यभयं। भाषणविषये अपि तथैव, यावत्पर्यन्तं मुखं न उद्घाटयति तावत्पर्यन्तं सङ्कोचः नापगच्छति, लज्जा नापगच्छति। तदर्थमपि भाषणप्रारम्भः करणीयः। किञ्च नियमानामपि नियमज्ञानमस्ति चेदपि समये शब्दस्य रूपं न ज्ञायते। परिषद् इति शब्दः अस्ति, तस्य षष्ठी विभक्ति एकवचनं परिषदः इति। परन्तु बहवः प्राध्यापकाः अपि शिक्षकाः अपि अधीतसंस्कृताः अपि संस्कृतपरिषदः इति वक्तव्ये संस्कृतपरिषदस्य इति वदन्ति। किमर्थं? परिषत् शब्दस्य परिषदः इति रूपज्ञाने सत्यपि योग्यसन्निवेशे परिषदः इति शब्दप्रयोगस्य अभ्यासः नास्ति इति कारणतः सः दोषः भवति। तर्हि एतादृशाणां दोषाणां निवारणाय अपि प्रयोगस्य अभ्यासः करणीयः, भाषणस्य अभ्यासः करणीयः। तदर्थमपि अस्माभिः संस्कृतेन भाषणं करणीयम्। किञ्च लिप्यां शक्तिः न भवति, ध्वनौ शक्तिः भवति। पठनं लेखनम् इति यदस्ति तत्र शक्तिः चैतन्यं न भवति, भाषायां चैतन्यं भवति। संस्कृतश्रवणमात्रेण शरीरे विद्युत्सञ्चारः भवति, संस्कृतभाषणेन व्यक्तौ आनन्दसञ्चारः। तदर्थमपि संस्कृतेन भाषणं करणीयम्। किञ्च भिन्नभिन्नप्रयोगाः अपि अभवन्। इदानीं तत्र हालेण्ड् मध्ये महर्षि महेशयोगी महोदयस्य शिष्यः कश्चन वैज्ञानिकः एकं शोधकार्यं कृतवान्। जर्मन्, इंग्लिश, स्पेनिश इत्यादि विदेशी भाषा श्रवणसमये, यूरोपीय भाषाणां तासां श्रवणसमये, भाषणसमये, पठनसमये मस्तिष्कोपरि कः कः परिणामः भवति, संस्कृतश्रवणसमये भाषणसमये कः परिणामः भवति इत्यस्य शोधकार्यं कृतवान्। तत्र यथा हृदयस्य परीक्षा ECG माध्यमेन भवति, मस्तिष्कस्य परीक्षा EEG माध्यमेन कुर्वन्ति। सः तथा कतिचन जनान् स्वीकृत्य ते जर्मन् भाषां यदा वदन्ति तदा EEG स्वीकृतवान्, डॉक्युमेंटेशन कृतवान्, लेखबद्धं कृतवान्। पुनः जर्मन् भाषा पठन समये EEG स्वीकृतवान्, जर्मन् भाषा श्रवण समये EEG स्वीकृतवान्। तथैव इंग्लिश भाषा पठन समये, श्रवण समये, भाषण समये, स्पेनिश भाषा पठन समये, भाषण समये एवं भिन्न भिन्न प्रकारेण तस्य EEG स्वीकृतवान्। तदनन्तरं तेषां द्वारा एव संस्कृतस्य EEG, संस्कृतश्रवणसमये, भाषणसमये, पठनलेखनसमये EEG स्वीकृतं, तस्यापि रेकार्डिंग् कृतं। ट्रान्सेण्डेण्टल् मेडिटेशन् तेषां द्वारा यदा कारितं तदा अपि EEG स्वीकृतम्। अन्ते परिणामः एतादृशः दृष्टः यत् जर्मन् भाषा, स्पेनिश भाषा, इंग्लिश भाषादीनां भाषण, पठन, श्रवण समये यत् EEG आसीत् जनानां सामान्य समयस्य EEG इव आसीत्। परन्तु संस्कृत भाषण, श्रवण, पठन समये यत् EEG स्वीकृतं तत्
ट्रान्सेण्डेण्टल् मेडिटेशन् इति भावातीत ध्यानं यदा कुर्वन्ति तदा यत् EEG आसीत् तत् समानम् आसीत्। एतादृशपरिणामः दृष्टः। अर्थात् संस्कृतभाषणस्य एतादृशलाभः अपि अस्ति। ट्रान्सेण्डेण्टल् मेडिटेशन् इत्यस्य यः प्रभावः भवति तस्य प्रभावः अपि अस्ति। मम कथनस्य तात्पर्यं देवभाषा संस्कृतम् इति यद् वदन्ति तस्य प्रत्यक्षप्रमाणम् अत्र संस्कृतभाषणसमये कथं तादृश अद्भुतपरिणामः भवति। देवभाषा इत्युक्ते देवानां भाषा इत्येव केवलम् अभिप्रायः न, देवानां भाषा इत्यपि तेन सह तत् तुल्यभाषा इति तादृशश्रेष्ठभाषा इति तस्य कथनस्य तात्पर्यं। तस्य प्रत्यक्षरूपम् एतदेव। संस्कृतश्रवणसमये भाषणसमये तादृशशक्तिसञ्चारः भवति, आनन्दसञ्चारः भवति। अपि च केवलम् एतावत् न, संस्कृतभाषणस्य भिन्नभिन्नपरिणामाः कथं। यदा वयं संस्कृतं शृणुमः तदा संस्कृतभाषाविषये या संस्कृतभाषया सह या परम्परा, यः इतिहासः सम्बद्धः अस्ति, लक्षवर्षाणाम् अस्माकं भारतदेशस्य परम्परा अस्ति, भारतदेशस्य इतिहासः अस्ति। सा परम्परा, सः इतिहासः संस्कृतभाषया सह सम्बद्धः। यदा वयं संस्कृतं शृणुमः तस्य सर्वस्य स्मरणं भवति। अपि च भावना आयाति वयं तेषां वंशजाः। संस्कृतसाहित्ये, संस्कृतवाङ्मये या उत्तुङ्गता अस्ति, ज्ञानस्य शिखरः अस्ति, तस्य स्मरणं भवति। तस्य परम्परायाः उत्तरदायिनः वयं। तेन च अस्मासु स्वाभिमाननिर्माणमपि भवति। देशविषये, राष्ट्रविषये, समाजविषये, परम्पराविषये स्वाभिमाननिर्माणमपि भवति। संस्कृतभाषामाध्यमेन एवं जनहृदयेषु, सामाजिकेषु स्वाभिमान